मुखं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। वस्तुतः मम यदा मम प्रियमित्राणि एकं मनसि बहु चिन्तितमासीत्, केनापि व्याजेन वयं प्रतिसप्ताहं मिलामः इति। तदर्थं किं करणीयम् इति बहुवारं चिन्तितं मया। तस्य कृते उपायः कः? तर्हि उपाये सति यदा किञ्चित् व्याकरणं वदामि चेत् तत्रापि नीरसता भवति किञ्चित् अनन्तरं, अथवा वेदान्तादिकं प्रतिपादयामि चेत् तत् इतोपि नीरसताजनकं भवति। तदपि विशेषतया रविवासरे अवकाशदिने भवान् वेदान्तचर्चां करोति इति वदन्ति। एतत् सर्वम् अपेक्षया अस्माकं मेलनार्थं तदा एवं मनसि विचारः आगतः, कस्यचित् एकस्य पुस्तकस्य अध्ययनं कुर्मः। वयम् एकस्य पुस्तकस्य अध्ययनं कुर्मः, तद् अत्यन्तं सरलं स्यात्, सारल्येन सह किञ्चित् जीवने आवश्यकं किञ्चित् अध्ययनं स्यात्, किञ्चित् भाषाविषयकं चिन्तनं स्यात्, तेन एवं किञ्चित् कौतुकास्पदं स्यात् इति। तेन अत्यन्तं सरलं, किं वदामः, शिक्षक तत्र शिक्षकस्य साहाय्यं विनापि पठितुं शक्यते, तादृशं किञ्चित् वयं पठामः इति मनसि आगतं। तादृशस्य चिन्तनं यदा आगतं तदा मनसि मम बाल्यकाले मया किञ्चित् अधीतं, किञ्चित् पठितं पञ्चतन्त्रम् इति मम स्मरणम् आगतम्। अहं चिन्तितवान्, बहवः कार्यकर्तारः अपि वदन्ति, महोदय वयं किञ्चित् पठामः। अस्तु नाम वयं पठामः, परन्तु पठनापेक्षया वयं किञ्चित् वाचनं कुर्मः इति अत्यन्तं महत्त्वपूर्णं। कारणं वाचनं विना पठनं न भवति। सामान्यतः वाचनं बहु न्यूनं भवति। पञ्चतन्त्रं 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 पञ्चतन्त्रम् इति वदन्ति, परन्तु वस्तुतः तस्य अन्तः किमस्ति, तत्र किम् अध्ययनं करणीयमस्ति, तत्र जीवनशिक्षणं नाम किम् अस्ति तत्र इत्यादि यदा वयं वदामः न, अस्माकं संस्कृतभारत्याः कार्यं नाम वयं वदामः भाषाशिक्षणं, शास्त्रशिक्षणं तथा जीवनशिक्षणम् इत्यादिकं वयं वदामः। तर्हि तत्र एकः भागः अस्ति, एषः जीवनशिक्षणमिति। तर्हि अत्र पञ्चतन्त्रमिति अहं स्वीकृतवान्। मम पृष्ठतः यानि चित्राणि दृश्यन्ते ततः एव भवन्तः ऊहितुं शक्नुवन्ति, वस्तुतः एताः पूर्णं कथाः पक्षिमृगादीनां, जन्तूनां, प्राणिनां, परन्तु तेन द्वारा तत्र सिद्धान्तानां, शास्त्राणां, नयानाम् इत्यादि भिन्नभिन्नविषयाः तत्र उपस्थापनं भवति। अत्यन्तसरलया भाषया, अत्यन्तसरलया रीत्या अत्र प्रतिपादितमस्ति। तर्हि अत्र मम उद्देशः, वयं सर्वे एकत्रिताः भवेमः, तेन सह एकत्रिताः भूत्वा वयं किञ्चित् तस्य वाचनं कुर्मः, इति अस्माकं उद्देशः। एवमस्ति, एतस्य अधिकम् इन्ट्रोडक्षन् इत्यादि आवश्यकता नास्ति, भवन्तः जानन्ति पञ्चतन्त्रं नाम किमस्ति इति। तथापि पञ्चतन्त्रस्य विषये इति तत्र कथामुखमिति ग्रन्थकारः स्वयमेव प्रतिपादयति। स्वयमेव प्रतिपादयति कृत्वा तत्र मया किमपि नास्ति। तत्र वयम् एवं सामान्यतः एकवारं वाचनं कुर्मः, किञ्चित् अल्पतया इत्यस्य विवरणं करोमि, तदनन्तरं वयम् अग्रे गच्छामः इति अस्माकं सम्प्रदायः। केचन वदन्ति ध्वनिः हरि ओम।
महोदयः भवतां ध्वनिः सम्यक् न श्रूयते इति अनेके जनाः दृश्यते। हरिः ओम्। क्षम्यतां, कदाचित् आम्, महोदयैः सह अस्माकं सम्पर्कः खण्डितः अस्ति। आशासे 5 निमिषेभ्यः महोदयः अस्माभिः सह पुनः उपस्थितः भविष्यति। कदाचित् अयं वर्षाकालः अस्ति, कदाचित् अतः कदाचित् कुत्रचित्। इदानीं श्रूयते वा? आं महोदय, इदानीं श्रूयते। इदानीं श्रूयते न? सम्यक्, अस्तु। अधुना महोदय अस्माभिः सह उपस्थितः मम यन्त्रस्य, मम कम्प्यूटर् समस्या किञ्चित् आगता। अहम् एतद् किं कीबोर्ड् उपरि पुस्तकमपि स्थापितवान् अस्मि, तेन कारणेन तत् कुत्रापि तत्र समस्या जाता। अस्तु, तर्हि वयम् आरम्भं कुर्मः। तर्हि कथामुखम् इति स्वयं तत्रैव अस्ति इति कृत्वा तत्र विशेषतया मया किमपि वक्तव्यं नास्ति, ततः एव वयम् अग्रे गच्छामः। अत्र श्लोकान् अथवा गद्यभागान् अहं पठामि, अत्र यथा यथा अस्ति तदनन्तरं सामान्यरूपेण तस्य अर्थं प्रतिपादयामि। उद्देशः नवीनानां शब्दानां परिचयः, सुभाषितानां परिचयः, पुनः वाचन अभ्यासः अथवा एक पुस्तकस्य वाचनं। वयम् एतद् किञ्चित् कानिचन सप्ताहाभ्यन्तरे एकं पुस्तकं पूर्णं पठामः इति अस्माकम् उद्देशः। एतदेव उद्देशः। अत्र बहु शास्त्रविवरणं वा तथा किमपि नास्ति। क्षमया उपविश्य कस्यचित् संस्कृतग्रन्थस्य वाचनम् इति अस्माकम् उद्देशः। एतद् 7 वादने अहं समापयामि। अद्य आरम्भदिवसः इति कृत्वा किञ्चित् कालः अग्रे गतः, परन्तु अग्रे एवं न भवति। यदा आरम्भसमये एव वयम् आरम्भं कर्तुं शक्नुमः। इदानीं मङ्गलश्लोकेन वयम् आरम्भं कुर्मः। अहं स्क्रीन् शेर् कृतवान् अस्मि, अन्यदापि भवतां सर्वेषां कृते एतस्य टेक्स्ट् प्रेषितवान् अस्मि। भवतां सर्वेषां हस्ते तद् टेक्स्ट् सन्ति। पठामः वयम्। ब्रह्मा रुद्रकुमारो रविवरुणयमा वह्निरिन्द्र कुबेर चन्द्रादित्यौ सरस्वत्युदधियुगनगा वायुरुर्वीं भुजङ्गा सिद्धा नद्योऽश्विनौ श्रीदितिरतिथिसुता मातरश्चण्डिकाद्या वेदास्तीर्थानि यज्ञा गणवसुमुनय पान्तु नित्यं ग्रहाश्च इति तत्र आरम्भे विष्णुशर्मा मङ्गलाचरणं करोति। तत्र मङ्गलाचरणे सर्वेषामपि देवतानां, सर्वेषामपि अन्य देवतानां वा भवतु, तत्र इदानीम् अग्रे अग्रे तत्र नयशास्त्रज्ञानां वा भवतु, सर्वेषाम् उल्लेखः भवति। तत्र पश्यतु, केषां पान्तु नित्यं ग्रहाश्च इति। पान्तु इति तत्र नित्यं पान्तु, पाठकांश्च रक्षन्तु इत्यर्थः। सर्वेषां पाठकानां रक्षणं कुर्वन्तु इत्यर्थः। के रक्षणं कुर्वन्तु इत्युच्यते चेत् ब्रह्मा रुद्रः कुमारः। ब्रह्मा इति ब्रह्मा अस्ति, रुद्रः रुद्रः, कुमारः स्कन्दः,
रविः सूर्यः, ब्रह्मा रुद्रः कुमारो, पुनः कः अस्ति रविवरुणयमाः। रविवरुणयमाः इति अस्ति। तत्र रवि इत्यपि पाठभेदः अस्ति, कुत्रचित् हरिवरुणयमाः इत्यपि अस्ति। तत्र रवि इति स्वीकरोति चेत् सूर्यवरुणयमाः इति स्वीकर्तव्यं। हरि इति चेत् विष्णु, वरुणः, यमः, वह्निः, इन्द्रः, कुबेरः, चंद्र आदित्यौ, चंद्रश्च आदित्यश्च चंद्रादित्यौ, चंद्रादित्यौ, पुनः सरस्वती, उदधि, सरस्वती अनन्तरं पुनः सरस्वती विद्या देवता, उदधि, उदधि इत्युक्ते चत्वारः समुद्राः, उदधि इति समुद्रं, चत्वारः समुद्राः, युगाः, कृत द्वापर त्रेत कलि, कृत तेत द्वापर, द्वापर अनन्तरं कलियुग इति चत्वारः युगाः। पुनः किमस्ति सरस्वती, उदधि, युग, नगा, नगा इति पर्वताः, नगा इति पर्वताः, वायुः, उर्वी भूमि, भुजंगाः सर्पाः, सिद्धाः, सिद्धाः इति सिद्धचारणाः इत्युच्यन्ते, सिद्धाः, नद्यः, अश्विनौ, अश्विनी देवता इति, श्रीः, श्रीः नाम लक्ष्मी, दिति, दिति इति तत्र तत्र एषा दैत्यानां माता दिति इति अस्ति। तदनन्तरं पुनः दिति अनन्तरं दिति अतिथिसुताः देवताः, अतिथिसुताः नाम देवताः, मातः चण्डिकाद्याः मातरः, मातरश्चण्डिकाद्याः, चण्डिकाद्याः मातरः देवताः, वेदाः चत्वारः वेदाः, तीर्थानि, तीर्थानि नाम अत्र वयं यदा पुण्यक्षेत्रे पुण्यतीर्थानि भवन्ति तानि सर्वाणि तीर्थानि, यज्ञाः, अग्निष्टोमादि यज्ञाः, सर्वे यज्ञाः, तदनन्तरं पुनः गण, गण, गणः, गणः नाम यदा शिवस्य, शिवस्य गणः इति वदति, शिवस्य भूतगणाः इति, अथवा देवगणाः वा भवन्तु, तथा गणः, सर्वे गणाः, देवगणाः वा भवन्तु, यदा भूतगणाः भवन्तु, एते सर्वे। वसु, वसु नाम अष्टावसु इति, वसवः, अष्टवसवः, अष्टवसवः, अनन्तरं सर्वे मुनयः, एते सर्वे मिलित्वा किं कुर्वन्तु इति वदन्तु, गणवसुमुनयः, ग्रहाश्च, सर्वे ग्रहाः, नवग्रहाः, सर्वे ग्रहाः च नित्यं पान्तु इति अस्ति, नित्यं पान्तु इति, अर्थात् नित्यं सर्वदा एतस्य ग्रन्थस्य अध्येतॄन् पाठकाश्च रक्षन्तु इत्यर्थः इति मङ्गलश्लोकः। अत्र मङ्गलश्लोके सर्वविध देवतानाम्, अन्येषां देवगणानां, चण्डिकादि मातॄणां, भुजङ्गानां, पृथिव्यप् तेज वायु आकाशादीनां सर्वेषां वेदानां, तीर्थानां, यज्ञानां सर्वेषामपि प्रार्थनां कृत्वा एते सर्वे अध्येतॄन् पाठकान् रक्षन्तु इति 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 आशास्य आचार्यः मङ्गलश्लोकस्य द्वितीयं मङ्गलश्लोकं प्रति गच्छति। द्वितीयं मङ्गलश्लोके एवमस्ति, तत्र किमस्ति, मनवे वाचस्पतये शुक्राय पराशराय ससुताय चाणक्याय च विदुषे नमोस्तु नयशास्त्रकर्तृभ्यः इति द्वितीयः श्लोकः एषः। मनवे वाचस्पतये शुक्राय पराशराय ससुताय चाणक्याय च विदुषे नमोस्तु नयशास्त्रकर्तृभ्यः इति। तत्र मनवे वाचस्पतये शुक्राय पराशराय ससुताय पराशराय इति अन्वयः कर्तव्यः। ससुताय पराशराय चाणक्याय च विदुषे नमोस्तु नयशास्त्रकर्तृभ्यः इति उक्तम्। अर्थात्
यदा एतस्य ग्रन्थस्य उद्देशः नाम नयशास्त्र अध्ययनमस्ति, अर्थात् नीतिशास्त्र अध्ययनमस्ति। तेन कारणेन अत्र सर्वे नयशास्त्रकर्तृभ्यः, अत्र कर्तारः तेषां नमस्कारं कुर्वन्ति। ते भिन्न भिन्न ग्रन्थद्वारा एते नयशास्त्रकर्तारः भिन्न भिन्न ग्रन्थद्वारा ते नयशास्त्राणि उक्तवन्तः। तर्हि एकः मनुस्मृति इति वयं जानीमः। मनवे पुनः मनु इति, पुनः कः अस्ति स्मृतिकारः मनुः। वाचस्पतये नाम देवगुरुः बृहस्पति, तस्मै। पुनः शुक्राय इत्युक्ते असुराणां देवः। न तन्न मम कोऽपि सन्देशः आगतः, तत् पश्य। मम ध्वनिः श्रूयते न? कश्चन सन्देशः आगतः चाट्। कृपया भवन्तः म्यूट् कुर्वन्तु। एकनिमेषः। महोदयः यावत् किञ्चित् वदति तावत्पर्यन्तम् अहम् एकां सूचनां वदामि। यदा वस्तुतः ज़ूम् मीटिंग तत्र 40 निमिषाणि यावत् एव भवति। यदा 40 निमिषाणि समाप्तानि भविष्यति तदा अस्माकं मीटिंग क्लोज एंड भविष्यति। तदा परन्तु अस्माकं कक्षायाः समयः 7:00 अस्ति। अतः पुनः अस्माभिः अत्र आगन्तव्यं भवति। अहं पुनः मीटिंग स्टार्ट करोमि। यदि मध्ये एव मीटिंग खण्डिता भवति चेत् पुनः अहं स्टार्ट करोमि। अस्तु महोदय। मम एक निवेदनमस्ति, यदा अर्जेंट यत्किमपि वक्तव्यमस्ति अहं सूचनीयः चेत् मह्यं सन्देशं प्रेषयतु चाट् बाक्स् मध्ये। अन्यथा कृपया नमस्कारादिकं न करोतु इति मम एका प्रार्थना। किमर्थमित्युक्ते मम ध्यानं तत्र गच्छति, अर्थात् किमपि भवन्तः मां वक्तुम् इच्छन्ति वा इति। अन्यथा भवन्तः यत्किमपि वक्तुम् इच्छन्ति तद् अन्म्यूट् कृत्वा मां वक्तुं शक्नुवन्ति। सर्वे अत्र उपविष्टाः मम परिचिताः सन्ति, कोऽपि अपरिचितः नास्ति। तेन भवन्तः निश्शङ्कं अन्म्यूट् करोतु, महोदय किञ्चित् वक्तव्यमस्ति इति वदतु, अनन्तरं श्रावयतु। रैट्। इदानीं स्मृतिकारः मनुः, देवगुरुः बृहस्पतिः, दैत्यगुरुः शुक्राचार्यः, पराशरः, अनन्तरं पराशरस्य पुत्रः वेदव्यासः। तदेव ससुताय पराशराय इत्युक्तं। पराशर ऋषिः, अनन्तरं ससुताय पराशराय। पराशर सुतेन तस्य पुत्रेण युक्तः पराशरः, उभयोरपि नमस्कारः। पुनः भवन्तः जानन्ति अर्थशास्त्रप्रणेता विद्वान् चाणक्यः। अत्र मुख्यतः चाणक्यस्य विषयः अत्र अधिकतया भवन्ति। तर्हि मुख्यतः चाणक्यः। तेन तत्र किं भवति, विद्वान्, अर्थशास्त्रप्रणेता च चाणक्यः इत्येतेभ्यः पुनः किम् उक्तं, पुनः एतेषां नामानि उक्त्वा एते चाणक्याय च अन्येभ्यः इतरेभ्यः इत्येतेभ्यः अन्येभ्यः च नीतिशास्त्रकर्तृभ्यः प्रणामः इति तत्र तस्य आशयः। पुनरेकवारं पश्यतु। मनवे वाचस्पतये शुक्राय पराशराय ससुताय चाणक्याय च विदुषे नमोस्तु नयशास्त्रकर्तृभ्यः इति। नयशास्त्रकर्तृभ्यः इत्युक्ते नयशास्त्रं नाम नीतिशास्त्रम्। नीतिशास्त्रमस्य अस्य विषयः। पूर्णतः पञ्चतन्त्रस्य विषयः नाम नीतिशास्त्रम् अस्ति। तेन कारणेन नीतिशास्त्रकर्तृभ्यः नमस्कारः इति विष्णुशर्मणः उद्देशः। अनन्तरं पुनः तृतीयं तत्र वदति, पुस्तकपरिचयं करोति। सकलार्थशास्त्रसारं जगति समालोक्य विष्णुशर्मेदं तन्त्रै पञ्चभिरेतं चकार सुमनोहरं शास्त्रम्। सकलार्थशास्त्रसारं
जगति समालोक्य विष्णुशर्मेदं तंत्रैः पंजभिः एतं चकार सुमनोहरं शास्त्रम् इति उक्तवान्। किमस्ति? सकलार्थशास्त्रसारं जगति समालोक्य विष्णुशर्मा इदम् इति पदच्छेदः। विष्णुशर्मा इदं तंत्रैः पंचभिः एतं चकार सुमनोहरं शास्त्रम् इति उक्तवान्। अर्थात् सकलार्थशास्त्रसारं जगति जगति अन्वयं पश्यामः तत्र चकार चकार शास्त्रं सुमनोहरं शास्त्रं चकार। एतत् सुमनोहरं शास्त्रं चकार। सुमनोहरं शास्त्रम् एतत् इत्युक्ते पंचतंत्रात्मक नामकम् इदं शास्त्रं चकार। कथं किं कृत्वा चकार? तत्र जगति स्थितानां सकलार्थशास्त्रसारं समालोक्य इत्यर्थः। अर्थात् विष्णुशर्मा कथं कृतवान्? जगति सकलार्थशास्त्रसारं समालोक्य विष्णुशर्मा इदं पंचभिः तंत्रैः एतत् सुमनोहरं शास्त्रं चकार। एतस्य पंचानां तंत्राणां समाहारः इति विग्रहः पंचतन्त्रम् इत्यस्य। पंचानां तंत्राणां समाहारः तत्र भवन्तः द्रष्टुं शक्नुवन्ति। तत्र स्क्रीन् मध्ये पंचतन्त्राणि तन्त्राणि इत्युक्ते नीतिसिद्धान्ताः इत्यर्थः। नीतिसिद्धान्ताः वा यत्र तत् तथोक्तम् इति वा इति इत्युक्ते पंचानां तंत्राणां समाहारः इति विग्रहः। पंचतन्त्राणि अथवा नीतिसिद्धान्ताः वा यत्र तत् तथोक्तम् इति वा इति तत्र पंचतन्त्रं तदेव तन्त्रैः पंचभिः एतं ग्रन्थम् अथवा एतं शास्त्रं कीदृशं शास्त्रम्? एतत् सुमनोहरं शास्त्रम्। अर्थात् अत्यन्तं मनोहरं शास्त्रमस्ति, शोभनमस्ति एतत्। तादृशं शास्त्रं किं कृतवान् इति चकार इत्यस्य विरचितवान् इत्यर्थः। तर्हि श्लोकस्य तात्पर्यं विष्णुशर्मा जगति स्थितानां सर्वेषामपि श्रेष्ठानाम् अर्थशास्त्राणां तदेव सकलार्थशास्त्रसारम् इति। सकलार्थशास्त्रसारम् इत्युक्ते किमस्ति? सर्वेषामपि श्रेष्ठानाम् अर्थशास्त्राणां सारं परिशील्य अर्थात् तत्र यद्यदस्ति तत् सर्वं परिशील्य मित्रभेदादिभिः अत्र 5 अध्यायाः भवन्ति। तद् भवन्तः अपि जानन्ति। तत्र अग्रे तद् वयं वदामः तत्र तस्य विषये पुनः। तथापि यथा मित्रभेदः, मित्रप्राप्तिः, काक उलूकीयं, पुनः लब्धप्रणाश अपरीक्षितकारकम् इति पंचभिः तंत्रैः अत्र पंचतन्त्राणि सन्ति। तत्र किं किमस्ति? मित्रभेदः, मित्रप्राप्ति, काकोलूकीयं, लब्धप्रणाशम् अपरीक्षितकारकम् इति पंचभिः तंत्रैः सुमनोहरं शास्त्रं चकार इति। एतावत् श्लोकत्रयम् अर्थात् सारं परिशील्य मित्रभेदादिभिः पंचभिः तन्त्रमिति प्रकरणम् इत्यर्थः। यदा भिन्नभिन्नग्रन्थेषु भिन्नभिन्न अध्याय इत्युच्यते, आन्निगम् इत्युच्यते, उल्लासम् इत्युच्यते, एवं भिन्नभिन्नप्रकारेण तत्र अध्याय चैप्टर् इत्यर्थे तत्र प्रयुज्यते। अत्र तु तन्त्रम् इति प्रकरणम् इत्यर्थः। तर्हि पंचभिः तन्त्रैः पंचभिः प्रकरणैः इत्यर्थः। उपेतं पंचतन्त्रनामकम् इदं शास्त्रं विरचितवान् इत्यर्थः। सकलार्थशास्त्रसारं जगति समालोक्य विष्णुशर्मेदं तन्त्रैः पंचभिरेतं चकार सुमनोहरं शास्त्रम् इति उक्तवान्। तदनन्तरम् इदानीं कथामुखस्य आरम्भः भवति। तद्यथा अनुश्रूयते किम् अनुश्रूयते? तद्यथा अनुश्रूयते अर्थात् एवमेवं श्रूयते। एतत् पंचतन्त्राख्यं शास्त्रं
परंपरया एवं श्रूयते इत्यर्थः। तद् यथा अनुश्रूयते, तद् यथा अनुश्रूयते इत्युक्ते तस्य आशयः पंचतन्त्राख्यं तद् शास्त्रं परंपरया अनुश्रूयते, एवमेवं श्रूयते। कथामुखमस्ति, कथाः अग्रे भवन्ति, इदानीं कथामुखं भवति। अस्ति दाक्षिणात्ये जनपदे महिलारोप्यं नाम नगरम् इति। पश्यतु, अत्यन्त सरलया वाचा प्रतिपादनमस्ति, अत्यन्तं सरलं, तत्र विवरणस्य आवश्यकता एव नास्ति। अस्ति दाक्षिणात्ये जनपदे महिलारोप्यं नाम नगरम् इत्यर्थः। दाक्षिणात्ये जनपदे महिलारोप्यं नाम नगरम् अस्ति। तत्र सकलार्थिकल्पद्रुमः, कृपया सकलार्थिकल्पद्रुमः सकलार्थिकल्पद्रुमः प्रवरम्